हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 14. दिनम्। अस्तु, 45तमः श्लोकः। अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनम् उद्यताः। अत्र पदच्छेदः। अहो बत महत् पापं कर्तुं व्यवसिताः वयं यत् राज्यसुखलोभेन हन्तुं स्वजनम् उद्यताः। पापं कर्तुं पुनः कर्तुं व्यवसिताः, तत्र सर्वत्र पुनः अनुस्वारसन्धिः, पुनः वयं यत् इत्यत्रापि अनुस्वारसन्धिः भवति। पुनः राज्यसुखलोभेन हन्तुं स्वजनं, तत्र हन्तुं इत्यत्रापि अनुस्वारसन्धिः भवति मकारस्य। अस्तु, अग्रे पदपरिचयं पश्यामश्चेत् व्यवसिताः नाम प्रवृत्ताः, सो वि एङ्गेज्ड् इति अर्थः तत्र भवति। प्रवृत्ताः। पुनः राज्यसुखलोभेन, वस्तुतः द्विधा तत्र विग्रहः भवितुम् अर्हति। राज्यस्य सुखं, राज्यसुखं, राज्यसुखे लोभः इति राज्यसुखलोभः इति। पुनः तत्र राज्यं च सुखं च इति राज्यसुखे, पुनः तयोः लोभः इति राज्यसुखलोभः इति द्विधा विग्रहः भवितुम् अर्हति। सो अयमेव अत्र विषयः। पुनः उद्यतः इत्यत्र पुनः प्रवृत्तः इत्येव तत्र अर्थः भवति। कर्तुं सिद्धः इति तत्र भावः। अत्र अन्वयं पश्यामः। अहो बत, अत्र वस्तुतः अहो बत इति एतत्तु दिक्वचनं भवति। दिक् इति वदामः खलु, विस्मये तथा आश्चर्ये वयं यदा दिक् इति वदामः तथा अहो बत इति प्रयोगः। अन्वयं पश्यामश्चेत् अत्र प्रथमं स्मः इति क्रियापदं भवति। अत्र वयं स्मः, अत्र वयं कीदृशाः स्मः? वयं व्यवसिताः स्मः। वयं we are all engaged here, we are all engaged. अत्र किं कर्तुं व्यवसिताः इत्युक्ते वयं महत् पापं कर्तुं व्यवसिताः. So we are all here to do a great sin. पुनः वयं कीदृशाः वयं स्मः? उद्यताः स्मः। पुनः वयं व्यवसिताः प्रवृत्ताः स्मः। पुनः किमर्थं वयं स्मः, अथवा किमर्थं तत्र महत् पापम् इति उक्तं, तत्र किं पापं भवति, अथवा किमर्थं वयं पुनः उद्यताः स्मः इति चेत् अत्र स्वजनं हन्तुम् उद्यताः स्मः। वयं महत् पापं कर्तुमपि व्यवसिताः स्मः इति तत्र अन्वयः गम्यते। पुनः तत्र स्वजनं हन्तुम् इति उक्तं, तत्र पुनः किमर्थं वयं, अथवा केन हेतुना वयं स्वजनं हन्तुम् उद्यताः स्मः इति चेत् तत्र राज्यसुखलोभेन वयं स्वजनं हन्तुम् उद्यताः स्मः। अत्र यद् राज्यसुखलोभेन, अतः येन कारणेन राज्यसुखलोभः भवति, येन कारणेन राज्यसुखलोभेन स्वजनं हन्तुं वयम् उद्यताः स्मः इति अर्थः। पुनः अत्र यत् शब्देन तत्र तत् शब्दः कुत्र अस्ति चेत् तत्र पूर्वतनश्लोकेषु यानि यानि कारणानि उक्तानि तानि कारणानि, तथैव अर्थः भवति अत्र। अतः अहो बत, वयं सर्वे अपि अत्र महत् पापं कर्तुं प्रवृत्ताः स्मः। अत्र पूर्वोक्तेषु उक्तैः कारणैः तथा राज्यसुखलोभेन च वयं स्वजनं हन्तुम् उद्यताः स्मः इति तत्र
पूर्णार्थः भवति. Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.